सूर्यग्रहणशौरये नमः ओम चक्रपाणये नमः ओम जनार्दनाय नमः ओम ज्योनये नमः ओम वामनाय नमः ओम ज्ञानपञ्जराय नमः ओम श्रीवत्सवक्षसे नमः ओम श्रीवल्लभाय नमः ओम ज्ञानप्रियाय नमः ओम गरुडध्वजाय नमः ओम भुवनेश्वराय नमः ओम श्रीमते नमः ओम त्रैलोक्यभूषणाय नमः ओम यज्ञमूर्त्याय नमः ओम जगत्क्रोधाय नमः ओम नवदृष्टये नमः ओम सनातनाय नमः ओम भक्तप्रियाय नमः ओम जगत्पूज्याय नमः ओम परमात्मने नमः धूपमाग्रापयामि प्रत्यक्षदीपं दर्शयामि धूपदीपं आचमनीयं समर्पयामि नैवेद्यः బండ పగిలిద్దా నేను కొద్దిగా వెనక్కి జరిగినా సరిపోతుంది మార్కులు పగిలైతే पूर्णं दधादेवदो धानिके एकदा ब्रह्मण उपहरति एकदैव यजमाना युक्तेजो दधाति आनंद कोलाहल कर्पूर सत्यनारायण स्वामी नमः पंचामृत स्नानमहं करिष्ये नारायण स्वामी देवताभ्यो नमः दीर्घायुराणि गुलोपहाराणि हानिमापल कमलापल काश्मीर फल वेदनार्चेन कदले फलान् निवेदयामि प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा शिवो मे अस्तु तदा शिवो प्रमादित वीरवेंकट सत्यनारायण नमः कर्पूर नीराजनमयामनिराजनमंत्रवादमणियं समर्पयामि वादेन सकलेन रक्षा श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु पापानि जन्मान्तरकृतानि च पानितानि विनश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापशम्भवः त्राहि मां कृपया देव शरणागतः మీరందరూ కూడా అక్కడ అక్షతలు వచ్చి అక్షతలు వేసేయాలండి అమ్మ